जय श्रीकृष्ण भगवद्गीतया हेरडन अध्याय वसुदे वसुतं देवङ्कं सचाणोरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् ॐ श्रीपरमात्मने नमः श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमौ तेषां के योगवित्थमाः श्रीभगवानुवाच मय्या ेष्यमनो ये मान् नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमामताः ये त्वक्षरमनिर्देशम् अव्यक्तं पर्युपासते सर्वत्र गमचित्यञ्च कूटस्थमचलम् ध्रुवम् सन्नियम् येन्द्रियग्रामम् सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषाम् अहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थमय्यावेशितचेतसां मय्येव मन आधत्स्व मयि बुद्धिन्निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वन्न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामि चाप्नुन्धनञ्जय अभ्यास्यप्यसमर्थोऽसि परमो भव मदर्थमपि कर्वाणि कुर्वन् सिद्धिमवाप्स्यसि अथैत्यदप्यशक्तोऽसि कर्तुम् मद्योगमाश्रितः सर्वकर्मफलत्यागन्तत कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासज्ञानध्यानं विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागश्छान्तिरनन्तरम् अध्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समद्दुःख सुखः क्षमे सन्तुष्टः सततं योगी यतात्मा दृढनि चाया हा मायर पिता मनो बुद्धिर्यो मत भक्तस्समे प्रिया हा द्विजते लोको लोकानो द्विजते चयः हा हर्षा मर्शा भयोध्वेगय मुक्तो यस सचमे प्रिया हा अनपेक्षश्रुचिर्दक्ष उदासीनो गतौ व्यतः सर्वारम्भः परित्यागी यो मद्भक्तः स मे प्रियः यो यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समः च मित्रे च तथामानापमानयोः शीतोष्णसुखदुःखेषु समस्सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनिसन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यतोक्तं पर्युपासते श्रद्धाधानामत्परमभक्तास्तेऽतीव मे प्रियः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः ॐ श्रीकृष्णार्पणमस्तु योगेशं सच्चिदानन्दं वासुदेवं रजप्रियं धर्मसंस्थापकं वीरं कृष्णं वन्दे जगद्गुरुं कृष्णं वन्दे जगद्गुरुम्